कावेर्योर्मध्यदेशे आदिवराह क्षेत्रे सुवर्णमकरी उत्तरदिग्भागे पद्मसरोवरी तीर्थसमीपे शुकपुरी अग्रहारे वर्तमाने व्यवहारिकजान्ध्रमाणेन प्रभवादि षष्ठी श्री विजयाभ्युदय नाम संवत्सराणामध्ये मंगलकर विश्वावसु नाम संवत्सरे दक्षिणा उत्तरायणे शिशिर ऋतु माघमासे कृष्णपक्षे चतुर्दश्यां शुभदितौ वासराः इंदुवासरयुक्तायां श्रवण नक्षत्रयुक्तायां श्री विष्णुयोग श्री विष्णुकरण शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायां अस्यां शुभदितौ श्री भगवदाज्ञया भगवत् प्रीत्यर्थं श्रीमन्नारायण प्रीत्यर्थं लोकक्षेमाभिवृद्ध्यर्थं राजराष्ट्राभिवृद्ध्यर्थं समस्त सन्मंगलाभाप्त्यर्थं अस्य यजमानस्य गोत्रोद्भवस्य अंदरू మీ గోత్రము మీ పేరు భార్యా పిల్లల పేర్లు అన్నీ కూడా ఒకసారి సంకల్పం చేసుకోండి எல்லாரும் உங்கள் பேரு गोत्रम नक्षत्रम उंगा आतले इरकड़ा पेर எல்லாமே संकल्प பண்ணிக்கோங்க सब लोग आपका गोत्र नाम स्मरण कीजिए संकल्प कीजिए చెప్పండి मम सह कुटुंबस्य क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्म अर्थ काम मोक्ष चतुर्विध फल पुरुष अर्थ सिद्ध्यर्थं धन कनक वस्तु वाहनान् अभिवृद्ध्यर्थं राजद्वारे सर्व कार्यान् अनुकूल सिद्ध्यर्थं महालक्ष्म्याः परिपूर्ण कृपा कटाक्ष सिद्ध्यर्थं विशेषतः మీరు ఏ కోరికతో అయితే ఈ కళ్యాణోత్సవ సేవను చేయిస్తున్నారు కోరిక కానీ ముక్కుబడి చెల్లింపు కానీ దాన్ని ఒకసారి అమ్మవారికి విన్నవించుకోండి స్వామి అమ్మవార్లకు విన్నవించుకోండి எதனால நீங்கள் இந்த கல்யாணோற்சவத்தை பண்ணிட்டு இருக்கீங்களோ அந்த கோரிக்கை ஒரு வாடி தாயாருக்கு விஞ்ஞாபனம் பண்ணுங்க जिस कामना के लिए आप ये कल्याणोत्सव कर रहे हैं उस कामना को एक बार माता जी को विज्ञापन कीजिए चपंडी मम मनोभीष्ट फल सिद्ध्यर्थं समस्त सन्मंगलान् प्राप्त्यर्थं श्री अलर्मेल मंगा समेत श्रीनिवास नित्य कल्याण महोत्सवम् आचार्य अनेन सहायेन कारयिष्ये अंदरू ఒకసారి గోవిందనామ స్మరణ చేయండి అలమేలు మంగ వరద గోవింద గోవింద श्री गुरुभ्यो नमः। श्री श्रीवत्सांकितं हृदि भावयामि। भक्तजनों, भागवत प्रियो, दर्शकों एवं श्रोताओं, आज के इस दिव्य पावन अवसर पर माघ मास के विशेषतः जो इंदुवार जो सोमवार का यह अवसर है, इस दिव्य पावन अवसर पर भगवान वेंकटेश्वर स्वामी तथा माता पद्मावती के विशेष कल्याण महोत्सव का हमें दर्शन सौभाग्य प्राप्त हो रहा है, जहाँ पर स्वयं साक्षात भगवान जो तीनों लोकों के स्वामित्व जो वहन करते हैं, वैसे दिव्यमंगल स्वरूप भगवान जो कल्याण गुणोल्लासम जैसे कहा जाता है, वैसे कल्याणभूत तत्वों को जो धारण करते हुए इन चराचर सृष्टि के स्वामित्व का वहन करते हुए जो भगवान समग्र सृष्टि में व्याप्त है, वैसे दिव्य पुरुष आज के इस कैंकर्य को स्वीकार करने हेतु यहाँ पर नित्य कल्याण चक्रवर्ती के रूप में वर के रूप में यहाँ पर विराज रहे हैं। भक्तजनों, भगवान एवं भगवती को प्रतिदिन यह कैंकर्य तिरुमल तिरुपति देवस्थानम द्वारा श्री तिरुचानूर क्षेत्र से समर्पित कराया जाता है तथा आचार्यगण श्री वैष्णव पांचरात्र आगमों का अनुसरण करते हुए विशेष रूप से यहाँ पर इस दिव्य कैंकर्य की परिपूर्ति करते हैं। भगवान जो स्वयं साक्षात नारायण है, जो स्वयंभू मूर्ति हैं, जो यहाँ इस क्षेत्र में प्रकट हुए हैं, उन दिव्य प्रभु की सेवा में अनंत सेवाएं यहाँ पर
प्रचलित कराई जाती हैं। सूर्योदय से लेते हुए भगवान एवं चंद्रोदय काल तक भगवान के इन दिव्य सेवाएं चलती रहती हैं। यहाँ विशेषत रूप से जो भगवती का दिव्य क्षेत्र है तिरुशुकपुरी, जहाँ स्वामिनी के रूप में साक्षात भगवती विराज रही हैं, श्री महालक्ष्मी श्री देवी जो हैं, उनको समर्पित करते हुए इस दिव्य मंदिर प्रांगण में उनके प्राकट्य स्थल जो पद्म सरोवर है, उस सरोवर के तट पर स्थित इस दिव्य आलय प्रांगण में देवी को अनंत सेवाएं समर्पित होती हैं। उन सेवाओं के दिव्य क्रम में यह कल्याणोत्सव की गिनती हो जाती है। भक्तजनों, भगवान जो शंख चक्र वरद एवं कटिमुद्राओं से सुशोभित होते हुए स्वयं लक्ष्मी को अपने वक्षस्थल पर धारण करते हैं, वह प्रभु जो श्रीनिवास के रूप में एवं नित्य कल्याण चक्रवर्ती के रूप में विराज रहे हैं, वह दिव्य प्रभु नमो देवादिदेवाय वेंकटेशाय श्रांगिणे जैसे कहा जाता है, वह प्रभु जो वेंकटेश्वर स्वरूप में श्रांगायुधों को, शरचापों को विशेषतः अपने आयुध रूपी सुदर्शन में धारण करते हैं, वह दिव्य मंगल स्वरूप भगवान यहाँ के कैंकर्यों को स्वीकार करने हेतु स्वयं पधारे हुए हैं। उन दिव्य आयुधादि, दिव्य आभूषण आदि विशेष अलंकरणों को स्वीकार करते हुए आचार्यों द्वारा समर्पित प्रत्येक कैंकर्य का यहाँ पर विशेष स्वीकरण कर रहे हैं। तथा यहाँ पर देवी जो पद्मावती है, जो साक्षात लक्ष्मी स्वरूपिणी है, जो कल्याणी कमले कांते कल्याण पुरणायिके कारुण्य कल्पलतिके पद्मावती नमोस्तुते जैसे कहा जाता है, वह भगवती जो साक्षात लक्ष्मी है, जो कल्याण स्वरूपिणी है, जो ज्योतिष स्वरूपिणी के रूप में समग्र विश्व में व्याप्त है एवं सृष्टि के पालनादि क्रियाओं में जो मग्न रहते हुए सृष्टि को अपने दिव्य वात्सल्यता से जो बर देती है, वैसे मंगल स्वरूपिणी मंगलदायिनी भगवती श्री साक्षात पद्मावती यहाँ वधु के रूप में विराजते हुए समग्र सृष्टि पर अपना या कल्याण तत्व रूप से समग्र सृष्टि में कल्याण एवं शुभत्व बने रहे, यह विशेष यहाँ पर संकल्पित किए कर्म को परिपूर्ण करा रही है। आचार्यों द्वारा जो यह पान के पत्ते हैं, जिनको नागवल्ली दल कहा जाता है, जो स्वर्ग से स्वयं पृथ्वी मंडल पर पहुंचा हुआ है, इन नागवल्ली दलों पर सुपारी को रखते हुए, जो नागवल्ली दलों के साथ रखते हुए, भगवान कुशाग्रों को रखते हुए, भगवान विश्वक्सेन का आवाहन करते हुए, उनको अलंकरण आदि विधियों के लिए अक्षतादि पुष्प एवं हरिद्रा आदि कुंकुम चरण उनको समर्पित करते हुए, भगवान को चूर्ण आदि विधियां समर्पित कर यह विशेष कैंकर्य समाप्त किया जाता है। जो भगवान विश्वक्सेन है, वह साक्षात श्रीमन महाविष्णु के दिव्य रूप ही हैं, जो भगवान के दिव्य कैंकर्यों को स्वीकार करते हुए निर्विघ्नता पूर्वक उनके दिव्य कैंकर्य विधियों को परिपूर्ण करते हैं। भक्तजनों, भगवान के इस दिव्य मंगल कैंकर्य में आचार्यगण पुण्याह वचन का कलश स्थापना करते हुए उस दिव्य कलश में सूत्रवती समेत श्री विश्वक्सेन का आवाहन कर पूजन आदि विधियां परिपूर्ण कर वरुण भगवान का आवाहन करते हैं। जिस वरुण भगवान का आवाहन कर जिन जल को अभिषिक्त कराया जाता है, जिस जल को अभिमंत्रित कराया जाता है, उस जल से भगवान के दिव्य कैंकर्य की परिपूर्ति होती है। तथा यह जो विशेषतः रजत कलश की यहाँ पर स्थापना हो रही है, रजत जो शांति को प्रदान देता है एवं मन के तत्व जो साक्षात चंद्रमा मनसो जाता है जैसे कहा जाता है, वह चंद्रमा का जो स्वरूप है वह रजत माना जाता है। उस रजत कलश में ध्यान करते हुए भगवान का पवित्रवते शुक्रेण देवदीद्यते कृत्वा कृतो कुम्रडो यत्ते पवित्रमर्चिषि विडतमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे विश्वदेवी पुनति देवी
देव्यागात् श्रीपक्वीस्तनवो वीतपृष्ठाः यामदन्तस्सधमात्येषु यज्ञस्यामपतयोरयीणा वैश्वानरो रश्मिभिर्मा पुनादो पादः प्राणेनेषुरोमयो भूः पृथिवी वैसापयोभिः गोदावरीकज्ञये मा पुनीता बृहद्भिस्रविदस्मिभिः परिशिष्टैर्देवमन्वभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनता तेनापो दिव्यङ्गसः येन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे पावमानेरध्येति शिभिः संहृतकं रसं सर्वगुं सपूतमस्नाति सुरितं मातरिश्वना पावमानेरयो अध्येति शिभिः संहृतकं रसं तस्मै सरस्वती गृहे क्षीरकं सत्पिर्मधोदकं पावमाने स्वस्त्ययनी सुदुघा हि वयस्वती संभृतो रसः ब्रह्मणे समृतकं हितः पावमानेर्तिसन्तुनः लोकमथ अमा पावान् समर्थकेन्दुनः देवैः समाभृता पावमाने स्वस्त्ययनीः सुदुघा हि घृतस्तुतः संभृतो रसः ब्रह्मणे समृतकं हितः तेन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यप्नन्तु मा राजावत्यं पवित्रम् सदाद्यामकं हिरण्मयं तेन ब्रह्मविदो वयम् भूतं ब्रह्म पुनीमहे सुनीति सह वा पुनातु स्वस्यावरुणः समीच्या यमो राजा प्रमृणाभिः पुनातु मा वेदामोर्जयन्त्या पुनातो भूर्भुवस्वः संयोरावृणीमहे यज्ञाय यज्ञपदये देवीः स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषज शन्नो अस्तु द्विपदे चतुष्पदे ॐ शान्तिः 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 प्राणगिरि प्राणः वै एषः यत् उपागुंसो अगंसो यत् उपागस्वग्रा इत्युपागुंसो अग्राहाग्रहाः रिक्यन्ते प्राणमिति प्राणं देव अनुप्रेतीयन्ति अरुणः स्वाहावेसिः प्रातः सवनगिति प्रातः सवने एव यज्ञं समिति स्थापयामि तेनादः समिति नाचरामि इति अष्टौ कृत्वा अग्रे अभीति शृणोति अष्टाक्षरे त्रिष्टाक्षराः गायत्री गायत्रं राजस्तवनमिति प्रातः सवनं राजस्तवनमिति प्रातः सवनम् एव तेन आप्नोति एकादशा कृत्वा द्वितीयम् एकादशाक्षरे एकादश अक्षराः त्रिष्टभं माध्यन्दिनं सवनं माध्यन्दिनम् एव सवनं तेन आप्नोति द्वादशा कृत्वा तृतीयं द्वादशाक्षरे द्वादशाक्षराः जगति जागतं तृतीयसवनमिति तृतीया सवनं तृतीयसवनमिति तृतीया सवनम् एव तेन आप्नोति एतां वा स्वाहा यज्ञस्य यज्ञस्थितेन सत्यच्छितिमिति संस्थितिः उवाच अस्कन्दाय स्कन्दं हि तद् यत् यज्ञस्य चिदस्यास्कन्दति अथो इति खलु आहो गायत्री वा प्रातः सवन इति प्रातः सवनेन अतिवादयित्यतिवादे इति अनतिवादुक इत्यादिवादुकः येन भ्रातृयः भवति यः एव
तस्मात् अष्टावष्टाविच्चष्टौ अष्टौ कृत्वा विशुद्धमित्यभिशुद्धं ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति पवित्रवन्त इति पवित्रवन्तः अन्ये ग्रहाः लिख्यन्ते किं पवित्र इति किं पवित्रः उपागुंसरित्युपागुंसो इति वाक् पवित्र इति वाक् पवित्रः इति ब्रूयादेव वाचः भवस्वावाजिन्ने इति आह वाचाय वाजेनं भवयति विष्णः कंसोभ्यामित्यकंसोभ्यामित्याह इति आह विष्णः हि एतौ अगुंसो इति यौ सोमस्य गभस्ति बोध इति गभस्ति पूर्णः इति आह गभस्तिना हि एनं भवयति देवः देवानां पवित्रं असि इति आह देवः हि एषः सन् देवानां पवित्रं येषां भागः असि तेभ्यः इति आह येषां हि एषः भागः तेभ्यः येनं गृह्णाति स्वाङ्कृतः असि इति आह प्राणमिति प्राणम् एव स्वम् अकृता मधुमतिरिति मधुमतिः रः इरः कृति इति आह सर्वं एव अस्मै इदं स्वदयति विश्वेभ्यः त्वान्द्रियेभ्यः दिव्येभ्यः पार्थिवेभ्यः इति आह उभयेषु देवमनुष्येष्विति देव मनुष्येषु प्राणानिति प्राणान् दधाति मनः त्वाः अष्टो इति आह मनः एव अच्युते पुरो अन्तरिक्षम् अन्वितिः इति आह अन्तरिक्षदेवत्य इत्यन्तरिक्षा देवत्यः हि प्राण इति प्राणः स्वाहा सुभव इति सुभवः सूर्याय इति आह प्राणा इति प्राणाः वै स्वभवस इति स्वभवतः देवाः तेषु एव परोक्षमिति परः क्षं जुहोति देवेभ्यः स्वाहा मरीचिपेभ्यः इति मरीचिपेभ्यः इति आह आदित्यस्य वै रश्मयः देवाः मरीचिपा इति मरीचिपाः देवां तदे भागधेयमिति भागाधेयं तान् एव तेन प्रीणाति इति कामयेता वरुषकः वर्जन्यः स्यात् इति नीचा हस्तेनानीति मृत्याते वृत्यो एव नीति गच्छति यं कामयेता अवरुषकः स्यात् इति उत्थानेनेत्युत्थानेन नीति मृत्याते वृत्यो एव उदिति गच्छति यदि अभिचरेदित्यभिचरेत् अवं यहि अथ स्वाहा होष्यामि इति ब्रूयात् आहुतिमित्याहुतिमो एव येनं प्रेप्सन्निति प्राईप्सन् हन्ति यदि दूरे स्यात् इति कपितो तिष्ठेत् प्राणमिति प्राणम् एव अस्यानुगत्येत्यनुगत्य हन्ति यदि अभिचरेदित्यभिचरेत् अमुष्य स्वाहा प्राण इति प्राणे साधयामि इति साधयेत् असन्नः वै प्राण इति प्राणः प्राणमिति प्राणम् एव अस्या साधयति षड्भिरिति षडेभिः अगुंसभिरित्यगुंसोभिः भवयति षडे वै ऋतवः ऋतुभिरित्यतुभिः एव येनं भवयति त्रिः भवयति त्रयः इमे लोकाः येभिः एव येनं लोकैः भवयति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति कस्मात् त्रयः पशूनां हस्तादानाः इति हस्तादानाः इति यत् त्रिः उपागुंसमित्युपागुंसं हस्तेन विगृह्णातीति विगृह्णाति तस्मात् त्रयः पशूनां हस्तादानाः इति हस्तादानाः पुरुषः अस्ति मर्कटः देवाः वै यत् यज्ञे अकुर्वत तत् असुराः अकुर्वत ते देवाः उपागुंसामित्युपागुंसौ यज्ञां समिति संस्थाप्यौ अपश्यन् ताम् उपागुंसामित्युपागुंसौ समिति स्थापयन् ते देवाः वज्रम् उद्यत्येत्युतो यज्ञा देवान् अभीति आयन्ता ते देवाः विद्युतः इन्द्रम् उवेति अधावन्नतामेन्द्रः अन्तर्यामे चन्दः यामेन अन्तः अदत्तानुते अन्तर्याम
यामस्येत्यन्तः यामस्य अन्तर्यामत्वमित्यन्तर्यामाद्वारुण्यते अन्तर्यामयित्यन्तः यामः लिख्यते भ्रातृजान एवादते यजमानः अन्तः धत्तेः अन्तः देहे दधामि जावा पृथिवी पृथिवी अन्तः उरु अन्तरिक्षं इति आहायेभिः एवालोकैः यजमानः भ्रातृजान अन्तः धत्तेः ते देवाः अब्रुवन् इन्द्रः वै अभूते चेत् भाजाम स्वाहा इति ते अब्रुवन् मघवन् इति मघवन् अन्विति नः एति भजा इति सजोषा इति सा जोषाः देवैः अवरैः वरैः च इति अब्रुवन् ये च एव देवाः वरेः च अवरे तान् उभयान् भजलिच्छनो आभजते सजोषा इति सा जोषाः देवैः अवरैः वरैः च इति आहाये च एव देवाः वरेः च अवरे तान् उभयान् अन्वा भजति नो आभजति अन्तर्यामयित्यन्तः यामे भगवन्निति भगवन्ने वादयस्व इति आहायज्ञात् एव यजमानं न अन्तः येति उपयाम गृहीत इत्युपयाम गृहीतः असि इति आहा अपानस्येत्यपानस्याधृत्यै यत् उभौ अपवित्रौ गृह्ये जाता प्राणमिति प्राणम् अपानहित्यपानः अनुनीति ऋच्छेते प्रमायुकैति प्रामायुकः शाते पवित्रवान् इति पवित्रवान् अन्तर्यामयित्यन्तः यामः गृह्यते प्राणापानयोरिति प्राणा अपानयोः विधृत्या इति विधृत्यैः प्राणापानामिति प्राणा अपानौ वै एतौ यत् उपागस्वन्तर्यामामित्युपागंसो अन्तर्यामो व्यान इति वेहनः उपागंसो सवनः इत्युपागंसो सवनः यं क्रामयेत प्रमायुक इति प्रामायुकः शाते इति असङ्गत्पृष्टा वित्तसंपृष्टो तस्या साधके व्यानेनेति विहनेन एव अस्या प्राणापानाविति प्राणा अपानौ वीकीच्छिनत्येतं कामयेत सर्वं प्रेतिमीयते यं कामयेत सर्वं आयुः याति इति संवृष्टौ तस्या साधयेते व्यानेनेति अनेन एव अस्या प्राणापानामिति प्राणा अपानौ समिति तनोति सर्वं आयुः येति वाक् वै येषायते इन्द्रवायवः यत् ऐन्द्रवायवाग्रा इत्यैन्द्रवायवा अग्राः ग्रहाः गृह्यन्ते वायो एव अनुप्रेति गन्ति वायुं देवाः अब्रुवन् सोमं राजानं अनामा इति सः अब्रवीते वरं वृणैः मदग्रा इति मदे अग्राः एव वः ग्रहाः गृह्यन्ति इति तस्मात् ऐन्द्रवायवाग्रा इत्यैन्द्रवायवा अग्राः ग्रहाः गृह्यन्ते तं अखन् सः अपूर्यते तं देवाः न उपेति अदृष्णुवन् ते वायुम् अब्रुवन् इमं नः स्वदया इति सः अब्रवीते वरं वृणैः मद्देवत्यानि इति मदे देवत्यानि एव वः पात्राणि उच्चान्ते इति तस्मात् नानादेवत्यानि इति नानादेवत्यानि सन्ति वायव्यानि उच्यन्ते तं येभ्यः वायुः एव अस्वदयत् तस्मात् यत् पूयति तत् प्रभात इति प्रभाते वीति सृजन्ति वायुः हि तस्य पवयिता स्वदयिता तस्य विग्रहमिति विग्रहणं न अविन्दन् सा अदितिः अब्रवीत् वरं वृणैः अथ
मया भीति गृह्णीत्वमु मद्देवत्या इति मद्देवत्याः एव वः सोमाः सन्नाः असन्न इति उपयामगृहीत उपयामगृहीत इत्युपयाम गृहीतः असि इति आह अदितिदेवत्या इत्यदिति देवत्या आह तेन यानि हि धर्मयानि दिदारूपयानि पात्राणि अस्यैतानि योनेः सम्भूतानि च सम्भूतानि चानि मन्मयानि दिमन्मयानि साक्षादिति साक्षात् तानि अस्यै तस्मात् एवम् आहावाक् वै पराची अव्याकृते कवि आकृताः अवदते ते देवाः इन्द्रम् अब्रुवन् इमां नः वाचं व्याकुर्विति वि आकुरु इति सः अब्रवीत् वरं वृणैः मह्यं च एव एषः वायवे च मह्यः गृह्यातैः इति तस्मात् ऐन्द्रवायवैन्द्रेन्द्रवायवः सः गृह्यते ताम् इन्द्रः मध्यतः अवक्रम्येत्यवक्रम्य व्याकरोदिति आकरोत् तस्मात् इयं व्याकृतेति वि आकृता वाक् उच्यते तस्मात् सकलेन्द्राय मध्यतः उच्यते द्विः वायवे द्वौ हि सः वरौ अवृणीता चित्रं देवाः अब्रुवन् सोमं राजानं हनाम इति ब्रवीदेवाहं सर्वस्यां वै अहं नित्यम् अस्तु इति तम् अब्रुवन् हनाम एव इति सः अब्रवीत् वरं वृणैः पयसा एव मे सोमं श्रीणन् इति तस्मात् मैत्रावरुणमिति मैत्रावरुणम् पयसा श्रीणन्ति तस्माद् पदवः अपेति अक्रामन् मित्रः सन् क्रूर अकः इति क्रूरम् इव वै येषः यः सोमेन यजते तस्माद् बसवः वेति क्रामन्ति यत् मैत्रावरुणमिति मैत्रावरुणम् पयसा श्रीणाति पशुभिरिति पशुभिः एव तद् मित्रम् समर्थयति अर्थयति पशुभिरिति पशुभिः यजमानम् पुरा खलु वावा एवं मित्रः अवेति मते क्रूर स क्रूराः पशवः क्रमिष्यन्ति इति तस्मात् एवम् अवृणीता वरुणं देवाः अब्रुवन् त्वया अगं स भवेत्यगं स भवा सोमं राजानं हनाम इति सः अब्रवीत् वरं वृणैः मह्यं च एव एषः मित्राय च सः ज्ञातैः इति तस्मात् मैत्रावरुण इति मैत्रावरुणः सः दृश्यते तस्माद् राज्ञाः राजानम् अगं बभुवेत्यगं सा भवाः वैश्वेदामैष्यं शूद्रेण शूद्रं न वै इदं दिवानाकम् आदिते व्यावृतमिद्यवि आवर्तम् ते देवाः मित्रावरुणाविति मित्रावरुणौ अब्रुवन् इदं नाविति वासयतम् इति सः अब्रूताः परं वृणामहे एकः एव आवते पूर्वः ग्रहादित्यातैः इति तस्मात् ऐन्द्रवायवैत्यैन्द्रवायवः पूर्वः मैत्रावरुणादिति मैत्रावरुणात् गृह्यते प्राणापानामिति प्राणापानौ हि एतौ यते उपागस्वन्तर्जामावित्युपागुंसो अन्तर्जामौ ततः वै इदं विधि औच्छत् यत् मैत्रावरुण इति मैत्रावरुणः गृह्यते व्युष्या इति विपुष्ट्यैः यज्ञस्य गिरः अच्युतः
इंदिरा रमण गोविंदा गोविंदा। भक्तजनों, भगवान श्री वेंकटेश्वर स्वामी तथा माता के इस दिव्य कल्याण महोत्सव में आचार्यगण इस उत्सव की परिपूर्ति करते हुए विशेष रूप से समग्र कल्याण जो विधि के रसम है उनको परिपूर्ण करते हुए यहाँ पर कन्यादान का सुमुहूर्त करवा रहे हैं, जहाँ पर माता का हाथ प्रभु के हाथों में तमाते हुए यहाँ विशेष रूप से भगवान वेंकटेश्वर स्वामी को उद्देशित करते हुए विशेष संकल्पों के साथ गोत्र नामों का उच्चारण करते हुए श्रीफल जो साक्षात नारियल है, जो साक्षी बनने का जो वेदों में वर्णित है, वैसे श्रीफल को यहाँ पर रखते हुए संकल्प लिया जाता है कि कन्याम कनक संपन्नाम कनकाभरणैर्युताम दास्यामि विष्णवे तुभ्यम ब्रह्मलोक जिगीर्षया। हे विष्णु स्वरूप भगवान, हमारी कन्या जो साक्षात समृद्धि स्वरूपिणी है, लक्ष्मी स्वरूपिणी है, हम आपको प्रदान करते हैं ताकि आप हमें ब्रह्मलोक की प्राप्ति दे सको। यह संकल्प लेते हुए विशेष रूप से जो समस्त सृष्टि के पालनहार के रूप में स्थित महाप्रभु एवं जगत जननी माता श्री पद्मावती का विवाह परिणय महोत्सव परिपूर्ण कराया जाता है। इस विवाह महोत्सव के दौरान भगवान को समग्र सृष्टि का उत्तरदायित्व यज्ञोपवीत के स्वरूप से भगवान को दिया जाता है तथा समग्र विश्व के यह जो शांति एवं विश्व में जो समृद्धि का स्वरूप है उसको प्रभु के अधीन होने को दर्शाते हुए प्रभु के दिव्य चरणों को यहाँ पर अभिषेक किया जाता है। इस दिव्य नारियल के अभिषेक से कन्यादान परिपूर्ण हुआ है। भक्तजनों, भगवान को समर्पित करते हुए यज्ञेश्वर नारायण को हवन विधि करते हुए भगवान को प्रसन्न करते हैं। तत्पश्चात मंगल सूत्र विधि से भगवान के हाथों से माता को मंगल सूत्र पहनाते हैं, जिन मंगल सूत्रों में स्वयं साक्षात सर्वमंगला स्वरूपिणी श्री महालक्ष्मी का आवाहन करते हुए परिपूर्ण कराया जाता है तथा माला परिवर्तन एवं आर्द्राक्षितारोपण जैसे दिव्य विधियों से भगवान को पीले चावल एवं भगवान माता को पीले चावल से अभिषिक्त करते हुए समग्र विश्व में कल्याणता के जो शुभ चिन्ह है वह बनाए रहे, यह संकल्प लेते हुए अभिषेक कराया जाता है। तत्पश्चात विशेष भोग निवेदन आदि विधियों के साथ साथ भगवान को समर्पित करते हुए यह कैंकर्य परिपूर्ण कराया जाता है। दर्शन करिए इस महान उत्सव का, जहाँ पर प्रभु के दिव्य अलौकिक दिव्य विवाह का दर्शन करने का सौभाग्य हमें प्राप्त हो रहा है। श्री वेंकटेश्वरा भक्ति चैनल हिंदी प्रसारण के माध्यम से हम यह दिव्य दर्शन करने का सौभाग्य पा रहे हैं। भगवान यज्ञेश्वर को समर्पित करते हुए यह दिव्य दर्शन का सौभाग्य पाइए तथा माता के दिव्य आलय शिखर का दर्शन करिए। शिखर दर्शनम सर्वपाप आश्विनम् अगन्धन्नेतः वै तौ यज्ञस्याजिरः प्रतीति अधत्ताम् यत् आश्विनः गृह्यते यज्ञस्य निष्कृत्य इति निःकृत्यै तौ देवाः अब्रुवन् अपूतौ वै इमौ मनुष्यचराविति मनुष्याचरौ भिषजौ इति तस्मात् ब्राह्मणेन भेषज न कार्यम् अपूतः हि एषः अमेध्यः यः भिषगतौ बहिष्पवमानेनेति बहिःपवमानेन पवयित्वा ताभ्याम् एतम् आश्विनम् अगृह्णन् तस्मात् बहिष्पवमान इति बहिः पवमाने स्तुते आश्विनः रिक्यते तस्मात् एवं विदुषा बहिष्पवमान इति बहिः पवमानः उपसद्य इत्युपसद्यः पवित्रं वै बहिष्पवमान इति बहिः पवमानः आत्मानं एव पवयते तयोः त्रेधा भैरज्यम् वीनीति अदधो अग्नौ तृतीयाम् अप्सुत्यपसो तृतीयाम् ब्राह्मणे तृतीयम् तस्मात् उदपात्रमित्युत पात्रम् उपनिधायेत्युपनिधाय ब्राह्मणम् दक्षिणतः निषाद्येति निषाद्य भेषजम् कुर्यात् यावत् एव भेषजम् तेन करोति समर्थकमिति साम् अर्थकम् अस्य कृतम् भवति ब्रह्मवादिनः इति ब्रह्मवादिनः वदन्ति तस्मात्
द्विदेवत्यात् एकपात्रा इत्येकपात्राः द्विदेवत्या इति द्विदेवत्याः गृह्यन्ते द्विपात्रा इति द्विपात्राः हूयन्ते इति यत् एकपात्रा इत्येकपात्राः गृह्यन्ते तस्मात् एकः दरतः प्राण इति प्राणः द्विपात्रा इति द्विपात्राः हूयन्ते तस्मात् द्वौ द्वाविति द्वौ द्वोः बहिष्टात् प्राणा इति प्राणाः प्राणा इति प्राणाः वै एते गते द्विदेवत्या इति द्विदेवत्याः पशवः इडायते इडां पूर्वां द्विदेवत्येभ्य इति द्विदेवत्येभ्यः उपपाक्वयेतेत्युपाक्वयेत पशुभिरिति पशुभिः प्राणानिति प्राणान् अन्तः दधीता प्रमायुक इति प्रामायुकः जाते द्विदेवत्यानि द्विदेवत्यान् भक्षयित्वा इडाम् उपेति क्वयते प्राणानिति प्राणान् एव आत्मन् धित्वा पशून् उपेति क्वयते वाक् वै ऐन्द्रवाय वैतेन्द्रायवः चक्षुः मैत्रा वरुण इति मैत्रा वरुणः श्रोत्रम् आश्विनः पुरस्तात् ऐन्द्रवायवमित्यैन्द्रावायवं भक्षयति तस्मात् पुरस्तात् वाचा वदति पुरस्तात् मैत्रा वरुणमिति मैत्रा वरुणं तस्मात् पुरस्तात् चक्षुषा पश्यति सर्वतः परिहारमिति परिहारम् आश्विनं तस्मात् सर्वतः श्रोत्रेण शृणोति प्राणा इति प्राणाः वै एते यते द्विदेवत्या इति द्विदेवत्याः अरिक्तानि पात्राणि साधयति तस्मात् अरिक्ताः अन्तरतः प्राणा इति प्राणाः यतः खलु वै यज्ञस्य विततस्य दिविततस्य न क्रियते तद् अन्विधीयज्ञ रक्षाकंसि अवेदि चरन्ति यत् अरिक्तानि पात्राणि साधयति क्रियमाणम् एव तद् यज्ञस्य सये रक्षसाम् अनन्वचारायेत्यननो अवचाराय दक्षिणस्य निर्धानस्येति हविः दानस्य उत्तरस्यामित्युत्तरस्याहं वर्तन्यां साधयति वाचि एव वाचं दधाति येति तृतीयसवनादिति तृतीयसवनादे परिदिशेदे यज्ञस्य सन्तत्या इति सन्तत्यै बृहस्पतिः देवानां पुरोहितः पुरोहितः आसीत् षण्डामर्काविति षण्डामर्कौ असुराणां ब्रह्मन्वन्त इति ब्रह्मन्वन्तः देवाः आसन् ब्रह्मन्वन्त इति ब्रह्मन्वन्तः असुराः ते अन्याः अन्यं न अशक्नुवन् अभिभवितुमित्यभिभवितुं ते देवाः षण्डामर्काविति षण्डामर्कौ उपेति अमन्त्रेन्त तौ अब्रूताहं परं वृणावहि ग्रहो येवानौ अत्र अपीति गृह्येताहम् इति ताभ्याम् एतौ शुक्रामन्थिनाविति शुक्रामन्थिनौ अगण्हन् ततः देवाः अभवन् परेति असुराः यस्य एवं विजितः शुक्रामन्थिनाविति शुक्रामन्थिनौ गृह्येते इति भवति आत्मनः परेति अस्य भ्रातृयः भवति तौ देवाः अपनुज्येत्यपानुज्याय आत्मनेः इन्द्राय अजुहवोः अपनुत्तावित्यपानुत्तो षण्डामर्काविति षण्डामर्कौः सः अपुनाः इति ब्रूयाते यं द्विष्यात् यं एव द्वेष्टि तेन येनोः सः अपेति नुरुतेः सः प्रथमः संकृतिरिति संकृतिः विश्वकर्मेति विश्वकर्माः इति एव येनोः आत्मने इन्द्राय अजुहवोः इन्द्रः हि एतानि रूपाणि करिकृत अचरत असौ वै आदित्यः शुक्रः चन्द्रमाः मन्थी अभिरिक्येत्यभिरिक्य प्राञ्चौ निर्दिक्रामतः तस्मात् प्राञ्चौ यन्तौ नावश्यन्ति प्रत्यञ्चौ आवृत्तेत्यावृत्या जुहुतः तस्मात् प्रत्यञ्चौ यन्तौ पश्यन्ति चक्षुषि इति वै एते इति यज्ञस्य यते शुक्रामन्थिनामिति शुक्रा
मंसिनौ नासिका उत्तरवेदिरित्युत्तरावेदिः अभितः परिक्रम्येति परिक्रम्य जुहुतः तस्मात् अभितः नासिकां चक्षुषी इति तस्मात् नासिकया चक्षुषी इति विधृते इति विधृते सर्वतः परिक्रामतः रक्षसाम् अपहत्य इत्यपहत्यै देवाः वै याः प्राचीः आहुतिरित्याहुतिः अजुहवुः ये पुरस्तात् असुराः आसन् तान् ताभिः प्रेति अनुदन्तायाः प्रतीचीः ये पश्चात् असुराः आसन् तान् ताभिः अपेति अनुदन्ता प्राचीः अन्याः आहूतय इत्याहुतयः हूयन्ते प्रत्यञ्चौ शुक्रामञ्चिनामिति शुक्रामञ्चिनौ पश्चात् च एव पुरस्तात् च यजमानः भ्रातृव्यान् प्रेति नदते तस्मात् देवराजीः प्रजा इति प्राजाः ये जीवीयन्ते प्रतीजीः जायन्ते शुक्रामञ्चिनामिति शुक्रामञ्चिनौ वै अन्विति प्रजा इति प्राजाः प्रेति जायन्ते आद्रीः च आद्याः च सुवीरा इति सुवीराः प्रजा इति प्राजाः प्रजनगन्निति प्राजनगन्ने परितिः शुक्रः शुक्रशोचिषेति शुक्रशोचिताः प्रजा इति सो प्रजाः प्रजा इति प्राजाः प्रजनगन्निति प्राजनगन्ने परितिः मन्थी मन्थि शोचिषेति मन्थी शोचिषा इति आह एताः वै सुवीरा इति सुवीराः याः अत्रीः एताः प्रजा इति सुप्रजाः याः आद्याः याः एव वेद अत्री अस्या प्रजेति प्राजा जायते न आद्या प्रजापतेरिति प्रजापतेः अक्षि अस्वयते तत् परेति अपतत् तत् विगङ्कतमिति विगङ्कतः प्रेति अभिसत् तत् विगङ्कतमिति विगङ्कतेः न अरमता तते यवः प्रेति अभिसते तते यवेद अरमता तत् यवस्य यवत्वमिति यवात्वं यते वैगङ्कतं मञ्चिपात्रमिति मञ्चि पात्रं भवति शक्तुभिरिति शक्तुभिः श्रीणाति प्रजापतेरिति प्रजापतेः ये बाधते चक्षुः समिति भरति ब्रह्मवाजनगिति ब्रह्मवाजिनः वदन्ति कस्मात् सत्यात् मन्थिपात्रमिति मन्थिपात्रं सदः न अश्नुते इति आर्तपात्रमित्यार्तपात्रं हि इति ब्रूयाते यत् अश्नुवीता अन्धः अध्वर्यो स्यात् आर्तिं येति रुच्यते तस्मात् न अश्नुते देवाः वै यत् यज्ञे अकुर्वताते असुराः अकुर्वताते देवाः क्रगणाग्रानित्याः ग्रयणाग्राने ग्रहान् अपसृतान् अगृह्णता ततः वै ते अक्रमः परीति आजन्ने यस्याजेवं विदुषा ग्रयणाग्रा इत्याग्रयणाग्राः ग्रहाः गृह्यन्ते अग्रमः एव समानानां परीति एति रुक्नवत्येति रुक्नावत्याः रुजा भ्रातृयवतैरि भ्रातृव्यावतः गृह्णे जाते भ्रातृव्यस्य एव रुत्वा अग्रमो समानानां परीति एति ये देवाः दिवि एकादशस्था इति आह एतावती वै देवताः ताभ्यः एव येनं सर्वाभ्यः गृह्णाति एषः योनिः विश्वेभ्यः स्वाहा देवेभ्यः इति आह वैश्वदेवैति वैश्वा देवः एषः देवतया वाक् वै देवेभ्यः अपेति अक्रामते यज्ञाय अधिष्ठमानाते देवाः वाजि अवक्रान्तायामित्यवक्रान्तायां तूष्णीं ग्रहान् अगृह्णता सा अमन्यता वाक् अन्तः यन्ति वै मा इति सा
आग्रयणं प्रति येति आगच्छते तद् आग्रयणस्य आग्रयणत्वमित्याग्रयण त्वं तस्माद् आग्रयणे वादेवीति सृज्यते यत् तूष्णीं पूर्वे ग्रहाः गृह्यन्ते यथा छादि इयति मे आकाः यदि न अवेदि रास्यामि इति वावसृजति द्युवा अवसृजति एवं तत् अध्वर्यो आग्रयणं गृहीत्वा यज्ञम् आरभ्य वाचं इति श्रियते त्रिहिं करोति गातॄन् एवाचते वृणीते प्रजापतिः वै एषा यत् आग्रयणः यत् आग्रयणं गृहीत्वा हि करोति करोति प्रजापतिः एवाचते प्रजा इति प्रजाः अभिधि जिघ्रति तस्मात् वत्सं जातं गौः अभिधि जिघ्रति आत्मा वै एषः यज्ञस्य यत् आग्रयणः सवने सवने अभिधि गृह्णाति आत्मन् एव यज्ञं समिति तनोति उपरिष्टात् एति नयति रेतः एव तत् ददाति अधस्तात् उपेति गृह्णाति प्रेति जनयति एव तत् ब्रह्मवादनयति ब्रह्मवादिनः वदन्ति कस्मात् सत्यात् गायत्री कनिष्ठा छन्दसा सति सर्वाणि सवनानि वहति इति एषः वै गायत्र्यै वत्सा यत् आग्रयणार्थम् एव तद् अभिनिवर्तमित्यभिनिवर्तं सर्वाणि सवनानि वहति तस्मात् वत्सम् अपागतमित्यपागतं गौः अभिनीति वर्तते शोधनो रोचमान शोभमान कल्याणः శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని
ओम इंद्रः वृत्राय वज्रं उदिति अगच्छते सः वृत्रः वज्रात् उद्यतादित्युते गतात् अभिभेते सः अब्रवीत् मामे प्रेतिहाः अस्ति वै इदं मयि मयि वीर्यं तदेते प्रेतिदास्यामि इति तस्मै उच्चं प्रेति अयच्छत् तस्मै द्वितीयं उदिति अगच्छते सः अब्रवीत् मामे प्रेतिहाः अस्ति वै इदं मयि वीर्यं ददते प्रेति दास्यामि इति तस्मै उच्चं एव प्रेति अगच्छते तस्मै तृतीयं उदिति अयच्छते तं विष्णुः अन्विति अधिष्ठता जहि इति सः अब्रवीत् मामे प्रेतिहाः अस्ति वै इदं मयि वीर्यं ददते प्रेति दास्यामि इति तस्मै उच्चं एव प्रेति अयच्छते तं निर्मायमिति निहिमायं भूतम् अहन्न यज्ञः हि तस्य माया आसीते वृक्षः गृह्यते इन्द्रियम् एवाडदे वीर्यं यजमानः भ्रातृव्यस्यावृन्ते इन्द्राय त्वाहा बृहत्पते इति बृहदेवतेः बृहस्पति इति आह इन्द्राय हि साहं प्रेति अगच्छते तस्मै हि त्वाहा विष्णवे त्वाहा इति आहायते एव विष्णुः अन्वतिष्ठते नो अतिष्ठता जहि इति तस्मात् विष्णुः अन्वा भजतीत्यनो भजति त्रिः निरति गृह्णाति त्रिः हि सः तं तस्मै प्रेति अयच्छते एषः ते योनिः पुनर्हविरिति पुनः हविः असि इति आह पुनः पुनरिति पुनः पुनः अस्मात् गृह्णातीति निः गृह्णाति चक्षुः वै एतद् यज्ञस्य यद् उक्ष्यः तस्मात् उच्चं हुतं स्तमाः अन्वायन्तीत्यनो आगन्ति तस्मात् आत्मा चक्षुः अन्वितीयते तस्मात् एकः यन्तं बहवः अन्वितीयन्ते तस्मात् एकः बहूनां भद्रः भवति तस्मात् एकः बह्वीः जायाः विन्दते यदि कामयेता अध्वर्युः आत्मानं यज्ञयशसेनेति यज्ञा यशसेना अर्पयेयं इति अन्तरा आहवनीयमित्याहवनीयं च विद्धानमिति हविः दानं चादिष्ठन् अवेति नगेते आत्मानं एव यज्ञयशसेनेति यज्ञा यशसेना अर्पयति यदि कामयेता यजमानं यज्ञयशसेनेति यज्ञा यशसेना अर्पयेयम् इति अन्तरा सदो हविद्धाने इति सदः हविद्धाने तिष्ठन् अवेति नयेते यजमानम् एव यज्ञयशसेनेति यज्ञा यशसेना अर्पयति यदि कामयेता सदस्यान् यज्ञयशसेनेति यज्ञा
यशसेना अर्पयेयम् इति सदा आलभ्येत्यालभ्या अवेदि नयेत् सदस्यान् एवायज्ञकशसेनेति यज्ञा यशसेना अर्पयति आयुः वै एतद् यज्ञस्य यद् ध्रुवः उत्तम इत्युत्तमः ग्रहाणां मृग्यते तस्मात् आयुः प्राणानामिति प्राणानाम् उत्तममित्युत्तमं मूर्धानं दिवः अरतिं पृथिव्याः इति आह मूर्धानं येवायेनं समानानां करोति वैश्वानरं वृताय जातम् अग्निम् इति आह वैश्वानरं हि देवतया आयुः उभयतो वैश्वानर इत्युभयतः वैश्वानरः लिख्यते तस्मात् उभयतः प्राणा इति प्राणाः अधस्ताः ते च उपरिष्टाः ते च अर्जुनः अन्ये ग्रहाः गृह्यन्ते अर्धी ध्रुवः तस्मात् अर्धी अवाङ्गे प्राणैति अर्धी अवाङ्गे प्राणैति प्राणः अन्येषाम् प्राणानामिति प्राणानाम् उपोक्त इत्युपउक्ते अन्ये ग्रहाः साध्यन्ते अनुपोक्त इत्यनुपउक्ते ध्रुवः तस्मात् अस्रा अन्याः प्रजा इति प्रजाः प्रतिष्ठन्तीति प्रतिष्ठन्ति मागुंसेन अन्याः असुराः वै उत्तरत इत्युत्तरतः पृथिवीं पर्याचिकीर्ष आदिगीर्षन्नतां देवाः ध्रुवेण दृगं हन्ने तद् ध्रुवस्य ध्रुवत्वमिति ध्रुवत्वं यत् ध्रुवः उत्तरत इत्युत्तरतः साध्यते धृत्यैः आयुः वै एतद् यज्ञस्य यत् ध्रुवः आत्मा होता यत् होतृचमस इति होतृचमसे ध्रुवम् अवनयति च्यवनयति आत्मन् एव यज्ञस्य पूर्णाहुतिमुत्तमान् जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अद्वयं वै पूर्णाहुतिः अद्यामेवं प्रतिष्ठति आदायाय विद्महे वासुदेवाय धीमहि तन्नो प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि
हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ